देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परंपरां। परम सम्माननीयाः व्यासश्री परिवारस्य महामान्याः सदस्याः संस्कृत मातुः यज्ञतम दायादाः संस्कृतस्य कृतिदत्त प्राणाः शास्त्रीय विद्वांसः अद्य अस्माकं आनन्दस्य अयं विषयः यह संस्कृत साहित्यस्य प्रचारार्थं प्रसारार्थं अस्माकं या प्रतिज्ञा कृता तया प्रतिज्ञया अधिकम् 100 व्याख्यानम् अद्य तु अस्माभिः प्रारभ्यते। अस्मिन् व्याख्याने अस्माकम् उत्कलस्य गौरवम् उररीकृत्य व्याख्यानं भविष्यति। तत्र व्याख्यातृरूपेण ये सन्ति ते अपि तिरुपति उत्कल पीठस्य निर्देशकाः डॉक्टर ज्ञानरंजन पंडा महोदयाः सन्ति। ज्ञानरंजन पंडा साक्षात् ज्ञानस्य मूर्तिमन्त प्रतीकाः। उत्कलस्य स्थिति यम देवम् आधारीकृत्य तम देवम् उत्कलात् बहिः संस्थाप्य येषां महत्त्वं सर्वत्रैव उत्तमतया प्रचारं कृत्वा जगन्नाथ तत्त्वस्य स्वतंत्र धारा आचार्यैः ज्ञानरंजन पंडा महोदयैः इदानीं तु प्रवाह्यते। अतः केवलं जगन्नाथस्य चर्चा यदा उत्कले अस्माभिः क्रियते तदा तु इमे बहुश्रमं स्वीकृत्य उत्कलीय परंपरायाः स्वातन्त्र्यं स्थापयितुं कृतोद्यमाः सन्ति। सौभाग्यात् अस्माकं प्रार्थनाम् अंगीकृत्य झटित्येव उत्कलस्य प्रचारः अस्तु यदा उच्यते तदा झटित्येव ते वदन्ति यत् अवश्यमेव अहं करिष्यामि। अतः तेषां महानुभावानाम् अद्य आगमनं। विषयस्तु अस्ति उत्कलस्य अर्वाचीन काव्यकृतिषु गवेषणाधार स्थालिपुलाकान्यायनेव पर्यालोचनं भविष्यति। यत्र तु गवेषकाणां कृते बहवः नवीन विषयाः समागमिष्यन्ति। एतदर्थम् अस्माभिः प्रार्थिताः। अद्य तु संयोजकत्वेन अस्माकं प्रियतमः आचार्यः प्रशान्त मोहला महोदयाः सन्ति। दुर्गा शरण रथ महोदयाः तु वैदिक मंगलार्थं समागताः। अस्माकं धनंजय भंज महोदयाः एव समागताः सन्ति। प्रोफेसर प्रमोद चंद्र मिश्र महोदयाः सर्वेषाम् अस्माकं गुरवः इदानीमिति श्लोकवाक्येनैव भवतां स्वागतं कर्तुं ते समागताः सन्ति। अत एव इदानीम् अहम् अनुरुन्धे अस्माकं दुर्गा शरण रथ महोदयाः वैदिक मंगलं करोतु। तदनन्तरं झटित्येव प्रशांत कुमार महला महोदय कार्यक्रममेव परिचालयिष्यन्ति। मन्यः दुर्गा श्री गुरुभ्यो नमः। हरिः ओम्। विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव पुनस्त्वादित्या रुद्रावसवः समिन्धतां पुनर्ब्रह्माणो वसुनीथ यज्ञैः घृतेन त्वं तन्वं वर्धयस्व सत्याः सन्तु यजमानस्य कामाः। तच्चक्षुर्देवहीतं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतग्नो शृणुयाम शरदः शतम्। हरिः ओम्। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयिमान्यः महर्षि वेदव्यास राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः समायोजितायाः अर्वाचीन काव्येषु गवेषणा धारा इति कार्यक्रमस्य सभापतयः
अस्माकं समेषां गुरवः प्रातस्मरणीयाः वाग्मिनः भारतमातुः योग्यपुत्रेषु अन्यतमाः विश्वायनं भारतायनं प्रभृतीनां महाकाव्यानां रचयितारः आचार्यः हरेकृष्ण सत्पथी महोदयाः जेषाम् आशीर्वादेन अयं कार्यक्रमः प्रचलति जेषाम् अनुप्रेरणया वयं सर्वे उद्बुद्धाः तेषां गुरुचरणानां कार्यक्रमस्य प्रारम्भे व्यासश्री परिवार पक्षतः अहं तेषां चरणकमलयोः साधुवादं नतिततिः विनिवेदयामि। पुनश्च भवन्तः जानन्ति अस्माकम् अपरे जे आचार्याः अस्माभिः सह संयोजिताः सन्ति ते साहित्यशास्त्रेषु कृतभूरि परिश्रमाः तलस्पर्शिणः विद्वांसः आशु कवयः जेषां विशिष्टा शैली वर्तते। अत्र उपस्थितेभ्यः सर्वेभ्यः ते श्लोकव्याजेन स्वागतं कुर्वन्ति। ते अपि अस्माकं समेषां प्रातस्मरणीयाः आचार्याः प्रमोदचन्द्र मिश्र महोदयाः जेषां विषये भवन्तः श्रुतवन्तः जेषां कृति विषये भवन्तः अपि श्रुतवन्तः ते अपि अस्माकम् आचार्याः तेषाम् आचार्याणां चरणवन्दनं कार्यक्रमस्य प्रारम्भे अहं करोमि। पुनः तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च अस्माकं समन्वयकाः ये भवन्ति ते इदानीं मणिपुरे निवसन्ति परन्तु छात्राणां यथा उपकारः भविष्यति भवन्तः सर्वे श्रुतवन्तः भारतवर्षस्य तत्र विभिन्नेषु प्रदेशेषु तत्र कुत्र संस्कृतस्य चर्चा कथं भवति के कवयः कुत्र काव्यं रचयन्ति अस्मिन् विषये ते सर्वं विलोक्य छात्राणाम् उपकारार्थं नूतनं विषयम् आनीय प्रतिरविवासरम् उपस्थापयन्ति। अतः छात्राणां कृते दत्तप्राणाः छात्रवत्सलाः अस्माकं समन्वयक महोदयाः आचार्याः बुद्धेश्वर षडङ्गिनः तेषामपि कार्यक्रमस्य प्रारम्भे अहं तेषाम् अभिवन्दनं करोमि स्वागतं च विदधामि। यथा भवन्तः शृण्वन्ति प्रतिरविवासरम् अस्माकं कनिष्ठ भ्रातृकल्पाः दुर्गाशरणरथ महोदयाः ते शृङ्गेरीतः कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं वैदिक मंगलाचरणं कुर्वन्ति तेषामपि अत्र अहम् अभिवन्दनं करोमि। तथा अद्य ये भवन्ति अस्माकम् आधारपुरुषाः तेषां विषये भवन्तः इतः पूर्वं श्रुतवन्तः। तिरुपतौ अवस्थितस्य राष्ट्रीय संस्कृत विश्वविद्यालयस्य साहित्य विभागे ते भवन्ति आचार्याः। अपि च तत्र उत्कलपीठस्य इमे भवन्ति निर्देशकाः। अतः तेषां कृते अद्य अयं विषयः उत्कलस्य अर्वाचीन काव्यकृतिषु गवेषणाधारः। मन्ये अस्माकं समन्वयक महोदयाः समीचीनं व्यक्तिमत्र चितवन्तः इति हेतोः तेषामपि अहं कार्यक्रमस्य प्रारम्भे व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि अपि च तेषाम् अभिवन्दनं करोमि। तेषां परिचयस्य आवश्यकता नास्ति यतोहि ते अस्माकं परिवारस्य सदस्याः। इतः पूर्वं ते अत्र विषयम् उपस्थापितवन्तः। ते भवन्ति अस्माकम् आचार्याः साक्षात् ज्ञानस्वरूपः ज्ञानरञ्जन पण्डा महोदयाः। इमे अपि उत्कलीयाः इति हेतुः उत्कलस्य काव्यकृतिषु गवेषणा धाराम् इमे सम्यक् उपस्थापयिष्यन्ति इति मनसि निधाय तेषाम् अत्र आमन्त्रणम् अस्माभिः कृतम् इति हेतुः कार्यक्रमस्य प्रारम्भे तेषामपि अहं साधुवादं विनिवेदयामि। यथा भवन्तः जानन्ति अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः ते कवि कोकिलाः साक्षात् सरस्वती तेषां कण्ठे निवसति। अत्र उपस्थितेभ्यः सर्वेभ्यः श्लोक माध्यमेन ते स्वागतं कुर्वन्ति इति हेतोः आचार्याः अनुरुध्यन्ते भवन्तः अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्तु इति आचार्याः। चतुर्मुखमुखं भोज वनहंसवधर्ममा मानसे राजतं नित्यं सर्वशुक्ला सरस्वती परमवन्दनीयाः अध्यक्षपादाः उपस्थिताः सर्वे
वन्दनीयाः विद्वद्वरेण्याः अस्माकं परमं सौभाग्यं यत् प्रति रविवासरं वयं कस्मिन्नपि अपूर्वे रमणीये कार्यक्रमे भवामः यत्र समग्रस्य देशस्य विद्वांसः रुण्डीभूताः भवन्ति। कारणं तु एकं, यतः संस्कृतभाषया व्याख्यानं भविष्यति तत् पुनः अस्यैव देशस्य कस्यचित् महनीयस्य कवेः समालोचकस्य वा विषये एवं भूतं कार्यक्रमं परिचालयति यत् अनुष्ठानं व्यासश्री नामकं तत्तु परमवन्दनीयं भवति। यतः एकेन सूत्रेण समग्रं देशं एकीकर्तुम् एतेषां प्रयत्नः विशेषतः सम्प्रति विश्व संस्कृत दिवसस्य परिपालनम् अस्मिन् समये जायते। अद्यापि अनेके कार्यक्रमाः समग्रे देशे भवन्ति संस्कृतस्य प्रचाराय प्रसाराय। तदर्थम् अस्यानुष्ठानस्यापि एवं भूतः कार्यक्रमः उत्तमं स्थानं बिभर्ति, नात्र संशीतिलेशः। पुनश्च अस्माकम् अन्यत् सौभाग्यं यत् अत्र जे अध्यक्षतां कुर्वन्ति ते अस्माकं परमवन्दनीयाः आचार्याः, येषां कण्ठतः श्रोतुं वयं सर्वदा उत्कण्ठिताः भवामः। तेषां आदौ कार्यक्रमस्य प्रारम्भे वयं स्वागतं कुर्मः। अपूर्वमत्या समलङ्कृतानां विश्वप्रसिद्धामितकीर्तिभाजां सुस्वागतं स्वागतमत्र कुर्वे सतां हरे कृष्ण महोदयानाम्। अपूर्वमत्या समलङ्कृताः एते अस्माकम् अध्यक्षपादाः। यदा यत्र कुत्रापि या कापि समस्या भवतु तस्याः समाधानार्थम् एतेषां यत् भगवत् प्रदत्तं बौद्धिकं धनं वर्तते तदेव समग्र विश्व कल्याणाय सर्वदा जायते। अतः अपूर्वमत्या समलङ्कृताः एवं भूताः अस्माकम् आचार्यपादाः विश्व प्रसिद्धाः अमितकीर्तिभाजः एतेषां वयं कार्यक्रमस्य प्रारम्भे स्वागतं सुस्वागतं व्याहरामः। अपूर्वमत्या समलङ्कृतानां विश्व प्रसिद्धामितकीर्तिभाजां सुस्वागतं स्वागतमत्र कुर्वे सतां हरे कृष्ण महोदयानाम्। पुनश्च अद्य अस्माकं सर्वेषां ज्ञानवर्धनाय आधार पुरुषरूपेण समायाताः सन्ति ज्ञानरञ्जन पंडा महोदयाः। व्यासश्री परिवारस्य अस्मिन् ज्ञानमण्डपे वयं तेषां स्वागतं कुर्मः। ज्ञानरञ्जन पंडानां विदुषां स्थिरधीमतां सादरं स्वागतं कुर्वे व्यासश्री ज्ञानमण्डपे। एतेषां वयं स्वागतं कुर्मः। पुनश्च अत्र जे संयोजनां कुर्वन्ति प्रशांत कुमार महला महोदयाः जे देवभाषानुरागिणः सन्ति, प्रति रविवासरं वयं पश्यामः ते कथं स्वमत्या तीक्ष्ण बुद्ध्या एवं भूतं कार्यक्रमं परिचालयन्ति। तेषामपि संयोजकानां वयं स्वागतं कुर्मः। श्री प्रशांत कुमाराणां देवभाषानुरागिणां सस्नेहं स्वागतं कुर्वे योजकानां सुभद्रुषाम्। पुनश्च जानन्तु भवन्तः व्यासश्री इति यत् अनुष्ठानं तान् अनुष्ठानं उज्ज्वलयितुं जे दिवारात्रं प्रचेष्टन्ते शुद्धबुद्ध्या ते भवन्ति समन्वयकाः बुद्धेश्वर षडङ्गिनः। तेषां वयं स्वागतं कुर्मः।
व्यासश्रीरुज्ज्वलाजेषां धीमतां शुद्धचेष्टया सादरं स्वागतं तेषां बुद्धेश्वर षडङ्गिनाम्। न केवलं एतत् वयं पश्यामः अत्र अनुक्षणं श्रोतृसंख्या वर्धते। ये श्रोतारः भवन्ति ते भवन्ति अस्माकं देशस्य महनीयाः आचार्याः, गवेषकाः, छात्राः, तलस्पर्शिनः विद्वांसः। तेषामपि वयं स्वागतं कुर्मः। तेषां समुपस्थित्या अस्माकं सर्वेषां महान् आग्रहः समुदेति। व्यासश्रीर्मधुराजेषां विदुषां सुसमागमात्। जेषां सुसमागमात् व्यासश्री मधुरा भवति। व्यासश्रीर्मधुराजेषां विदुषां सुसमागमात् सादरं स्वागतं से तेषां समेषां स्थिरचेतसाम् एवं भूतानां विद्वद्वराणां वयं बारं स्वागतं कुर्मः। जयतु भारतं, जयतु संस्कृतम्। वयं कृतकृत्याः आचार्याः इति हेतोः व्यासश्री परिवार पक्षतः भवतां चरणकमलयोः पुनः एकवारं प्रणतिततिः विनिवेदयामि। यथा भवन्तः सर्वे जानन्ति, अस्माकं सभापतयः आचार्याः हरिकृष्ण सत्पथी महोदयाः यदा कदाचित् अवसरः आगच्छति ते उत्कलस्य गौरवं प्रचारयितुं यतन्ते। इति हेतोः इदानीम् अस्माकम् आचार्याः अनुरुध्यन्ते अस्य कार्यक्रमस्य बीजं, कार्यक्रमस्य वैशिष्ट्यम् अस्मिन् विषये अस्माकं पुरतः उपस्थापयन्तु, अपि च अस्माकं समेषां कृते आशीर्वचनं प्रयच्छन्तु इति। आचार्यः। धन्यवादाः प्रशांत महला महोदयाः। व्यासश्री परिवारस्य सर्वेभ्यः सदस्येभ्यः नमो नमः। अस्माकं परमं सौभाग्यं बुद्धेश्वर षडङ्गी महोदयः समन्वयकरूपेण अस्य कार्यक्रमस्य परिचालनां करोति। सः सर्वदा अस्माकं प्रशंसाभाजनं भवति। अस्माकं मुख्याः उपदेष्टारः आचार्याः प्रमोदचन्द्र मिश्र महोदयाः सर्वदा एव व्यासश्री परिवारं प्रति तेषां श्रद्धाभावः विद्यते, आदरभावः अस्ति। ते सर्वदा एव अस्माभिः सह सम्पृक्ताः सन्तः अस्मान् प्रोत्साहयन्ति, अस्मान् अग्रे सारयन्ति। तेभ्यः महोदयेभ्यः अहं व्यासश्री परिवार पक्षतः कृतज्ञतां विनिवेदयामि। अद्य अस्माकं महत् भाग्यं सौभाग्यं यत् तिरुपति केन्द्रीय संस्कृत विश्वविद्यालयस्य साहित्य विभागस्य अध्यापकः आचार्यः श्रीमान डॉक्टर ज्ञानरंजन पंडा महोदयः एव रिसोर्स पर्सन रूपेण वा आधार पुरुष रूपेण योगदानं कृत्वा उत्कल प्रदेशे साम्प्रतिक काले जानि जानि काव्यानि वा संस्कृतेन जानि जानि विषय वस्तूनि विरचितानि तेषां प्रसंगे गवेषणाधारा कीदृशी प्रचलति, अग्रिमकाले च गवेषणाधारा कीदृशी भवेत्, येन अस्माकं सर्वेषां कवीनाम् अथवा कथाकाराणाम् अथवा इतिहासकाराणां मनसि यत् आभिमुख्यम् अस्ति तस्य आभिमुख्यस्य अनुसन्धानद्वारा स्पष्टरूपेण परिप्रकाशनं भविष्यति। तद्विषये ते अस्मान् अद्य उद्बोधयिष्यन्ति। तेभ्यः अपि अहं व्यासश्री परिवार पक्षतः कृतज्ञतां विनिवेदयामि। अत्र अस्मिन् आलोचनाचक्रे बहवः एव तरुणाः प्रवीणाः विद्वांसः योगदानं कुर्वन्ति। एतत्तु अस्माकमेव महत् भागधेयं यत् बहवः प्राक्तन कुलपतयः, साम्प्रतिक कुलपतयः, कुलसचिवाः, आचार्याः, तरुणाः अध्यापकाः तथा अनुसन्धातारः, विद्यार्थिनः सर्वे अत्र योगदानं कुर्वन्ति।
योगदानस्य एतदेव आभिमुख्यं भवति। जे जनाः विद्वांसः अत्र आधारपुरुषरूपेण योगदानं कुर्वन्ति ते सर्वे एव लब्धप्रतिष्ठाः एव भवन्ति। अतः ते तु अनुसन्धाननिपुणाः दक्षाः आचार्याः। तेषां मुखकवलात् यत् श्रूयते तत् अस्माकं अनुसन्धानपद्धतौ अवश्यमेव उपादेयं लाभदायकं भवति इति मत्वा सर्वे विशेषतः तरुणाः अनुसन्धातारः विद्यार्थिनः बहवः योगदानं कुर्वन्ति। जे प्रवीणाः विद्वांसः अत्र उपस्थिताः सन्तः अस्मान् प्रोत्साहयन्ति तेभ्यः सर्वेभ्यः अहं व्यासश्री परिवार पक्षतः कृतज्ञतां विनिवेदयामि। जेत तरुणाः एव अनुसन्धातारः विद्यन्ते, विद्यार्थिनः विद्यन्ते, तेभ्यः सर्वेभ्यः एव अहं शुभाकांक्षाः शुभाशीर्वादं च विनिवेदयामि। सुहृदः, अस्माकं व्यासश्री परिवारस्य वा अस्य अनुसन्धान केन्द्रस्य इदमेव मुख्यं लक्ष्यं भवति। जत्र कुत्रापि अनुसन्धानं प्रचलति तत् अनुसन्धानं सर्वदा मौलिकं भवतु। अनुसन्धानक्रमे किमपि नवीनं तत्त्वं, नूतनं तत्त्वं वा इनोवेटिव थॉट्स एव परिप्रकाशितं भवतु। तदर्थं वयं सर्वेषाम् एव सहायताम् एव गृहीत्वा वयं किं कुर्मः न जे अनुसन्धातारः सन्ति तेषां कृते वयमेव मार्गदर्शनं कुर्मः। अतः उत्कल प्रदेशे यदि भवन्तः आलोचयिष्यन्ति तर्हि एतदेव ज्ञायते यत् उत्कल प्रदेशः भवति एकः सर्वोत्कृष्टः प्रदेशः न केवलं भारतवर्षे अपि तु पृथिव्याम्। एतदर्थम् उक्तम् उत्कलस्य समो देशो नास्ति महीतले। वर्षाणां भारतं श्रेष्ठं देशानाम् उत्कल स्मृतः। उत्कलस्य समो देशो नास्ति महीतले। स्कंद पुराणस्य 6 अध्याय पुरुषोत्तम महात्म्यस्य 6 अध्याय उत्कल प्रदेशस्य बहुधा वर्णनम् एव कृतम्। उत्कल प्रदेशस्य जनाः कथम 18 विद्यासु प्रवीणाः आसन्, कथम ते अतिथि देवो भव इति मंत्रस्य सर्वे एव तत्र पूजकाः आसन्। पितृदेवो भव, मातृदेवो भव इति वैदिक मंत्रः तेषाम् उत्कलीयानाम् अंतःकरणेषु सर्वदा निरन्तरमेव झङ्कृतः आसीत्। तत्र विद्या विनय संपन्नाः उत्कलीयाः, आतिथ्यपरायणाः उत्कलीयाः, जगन्नाथस्य सेवकाः उत्कलीयाः, आध्यात्मिक ज्ञान संपन्नाः उत्कलीयाः, संस्कार संपन्नाः उत्कलीयाः, यज्ञ कार्य धुरंधराः उत्कलीयाः, विभिन्न प्रकार वाणिज्य कर्मणि अपि निरन्तरं संपृक्ताः उत्कलीयाः। एवं प्रकारेण उत्कलीयानां कला कौशल निपुणाः एव उत्कलीयाः। एवं प्रकारेण उत्कलीयानां बहुनां गुणानां विषये स्कंद पुराणे वर्णना दृश्यते। सम्प्रति जे कवयः विशेषतः उत्कल प्रदेशस्य प्रसंगे वा संस्कृत भाषायाम् उत्कल प्रदेशस्य कवयः लिखन्ति तेषां विषयस्तु व्यापकः भवति। केचन उत्कल प्रदेशस्य सारस्वत सौरभं प्राकृतिक सौंदर्यम् अथवा उत्कल प्रदेशस्य ऐतिह्यम् अथवा उत्कल प्रदेशस्य शाश्वत गौरवम् आधारीकृत्य यदा कवितां वा काव्यानि लिखन्ति। अन्ये च राष्ट्रभक्तिम् उत्कल प्रदेशस्य भारतवर्षस्य स्वाधीनतायाः कृते यत् योगदानम् अस्ति, स्वाधीनता संग्रामे जे आत्मोत्सर्गं कृतवन्तः तेषां विषये अपि बहूनि काव्यानि विलिखितानि विरचितानि सन्ति। यथा दिगंबर महापात्र महोदयानां सुरेंद्र साय चरितम् इति एवं प्रकारेण प्रबोध मिश्र महोदयानाम् उत्कल देशस्य प्राधान्य प्रसंगे विशेषत्व प्रसंगे बहूनि काव्यानि अपि विरचितानि सन्ति। सर्वेषां नामानि अहं न ग्रहीतुम् इच्छामि। तत्र एका एव सुदीर्घा तालिका विद्यते अस्माकं महाकविनां कविनां नाम्नाम् एव।
पुनश्च केचन उत्कल्याः संस्कृत कवयः उत्कल प्रदेशस्य प्रशासन धाराम् आधारीकृत्य काव्यानि अपि लिखन्ति। केचन पौराणिकं कथावस्तु आधारीकृत्य वैदिकं तत्त्वम् आधारीकृत्य काव्यानि विरचद्य अस्माकम् उत्कल प्रदेशस्य पौराणिकीं परम्परामेव प्रख्यापयन्ति। उत्कल प्रदेशस्य आराध्य देवः भवति भगवान् जगन्नाथ। जगन्नाथम् आधारीकृत्य बहूनि काव्यानि विरच्यन्ते, विरचितानि च सन्ति साम्प्रतिक युगे। एवं प्रकारेण उत्कल प्रदेशस्य जे विशिष्टाः एव उत्कल भाषायां कवयः भवतु वा इतिहासकाराः भवन्तु वा प्राक्तनः संस्कृत विद्या विशारदाः भवन्तु, यथा पठाणि सामन्त महोदय प्रभृतयः, तेषां जीवनवृत्तम् आधारीकृत्य अपि बहवः कवयः काव्यानि विरचयन्ति। एवं प्रकारेण उत्कल प्रदेशस्य संस्कृत वाङ्मयं प्रति यत् योगदानं तत् योगदानमेव व्यापकं भवति। तत् योगदानं तु असाधारणं भवति, तत् योगदानं तु अतुलनीयं भवति। एतदर्थं ये कवयः सर्वदा एव प्रचेष्टां कुर्वन्ति तेभ्यः वयम् अद्य एव अस्माकं कृतज्ञतां विनिवेदयिष्यामः। कुतः ते अस्माकम् आदर्शस्थानीयाः, ते अस्माकम् अनुप्रेरकाः, ते अस्माकम् उत्साहदायिनः भवन्ति। अतः आगच्छन्तु सर्वे तादृशानां कवीनां जानि जानि रमणीयानि काव्यानि सन्ति, जा रमणीयाः कविताः विद्यन्ते, तासां कवितानां विषये तेषां काव्यानां विषये वयमद्य आलोचयिष्यामः। काव्यानां प्रसंगे गवेषणाधारा कीदृशी भवेत् परवर्तिनि काले तद् विषये अपि अस्माकं कृते सूचनां प्रदास्यन्ति। अस्माकम् आधार पुरुषः श्रद्धेयः स्नेहभाजनं ज्ञानरञ्जन पंडा महोदयः। अतः जे अत्र योगदानं कुर्वन्ति तेभ्यः पुनरेकवारं सर्वेभ्यः अहं कृतज्ञतां विनिवेद्य आधार पुरुषाणां स्वागतं सुस्वागतं कृत्वा विरमामि विस्तरात्। धन्यवादाः, नमस्कारः। वयं धन्याः कृतकृत्याः आचार्याः। भवन्तः उत्कलस्य सर्वं वैशिष्ट्यम् अत्र भवन्तः प्रतिपादितवन्तः। कथम् उत्कलीयाः सर्वगुणसम्पन्नाः, कथम् अतिथिपरायणाः, उत्कृष्टा कला विद्यते यत्र स भवति उत्कलः। एवं प्रकारेण भवन्तः उत्कलस्य वैशिष्ट्यं प्रतिपादितवन्तः। इति हेतुः वयं सर्वे धन्याः, आनन्दिताः, प्रफुल्लिताः। भवताम् आशीर्वादेन वयं सर्वे अग्रे गच्छामः। इति हेतुः व्यासश्री परिवार पक्षतः भवतां चरणकमलयोः पुनः एकवारं प्रणतिततिः विनिवेदयामि। तर्हि इदानीं प्रकृतम् अनुसराम। भवन्तः यथा श्रुतवन्तः अद्य अस्माकम् आधारपुरुषाः भवन्ति। तत्र तिरुपतौ अवस्थितस्य जातीय संस्कृत विश्वविद्यालयस्य डायरेक्टर ओडिशा चेयार उत्कलपीठस्य निर्देशकाः भवन्ति अस्माकम् आधारपुरुषाः ज्ञानरञ्जन पंडा महोदयाः। तेषाम् अद्य आलोच्य विषयः वर्तते उत्कलस्य अर्वाचीन काव्यकृतिषु गवेषणाधारा। तर्हि सर्वे आगच्छन्तु। इदानीं वयं शृणुमः उत्कलस्य अर्वाचीन काव्यकृतिषु गवेषणाधारा। आचार्य नमो नमः सर्वेभ्यः। सर्वमंगल्य मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमो सदसि सदस्पतयश्च अत्र उपस्थिताः मम प्रातः स्मरणीयः गुरवः आचार्यः हरिकृष्ण सत्पथि महोदयः। तेषां प्रणतिपुरस्सरम् अभिवादनं मया क्रियते आदौ। तदनु मम गुरवः आचार्यः प्रमोद चंद्र मिश्र वर्याः तेषां
आदय युगलयोः अपि मम प्रणामाः विनिवेद्यन्ते। वस्तुतः अद्य यः विषयः भवति उत्कलीय काव्य अर्वाचीन काव्यकृतिषु गवेषणाधारा इति। अयं विषयः कदाचित् ममैव गुरुवर्याणां ये कृतयः भवन्ति तेषु कृतिषु अपि अयं विषयः मम यद् विषयः अस्ति अयं विषयः मया सम्पादयितुं शक्यते इति। सर्वेषां यद्यपि परिचयः सर्वेषां कवीनां काव्यकृतीनां परिचयः कर्तुं न शक्यते, परन्तु एतेषां कविवर्याणां ये अस्माकं हरेकृष्ण सत्पथि महोदयानां भवतु प्रमोद चंद्र मिश्र वर्याणां भवतु अनेन अपि कर्तुं शक्यते। वस्तुतः इमे गुरवः अस्माकं जगन्नाथ संस्कृत विश्वविद्यालये मणितुल्याः भवन्ति, मणयः भवन्ति। न केवलं साहित्य विभागस्य अपि च भारतवर्षस्य इमे तावत् संस्कृत मणित्वेन इदानीं राराजन्ते। अस्माकम् इदानीं ममैव पार्श्वे इदानीं यदा अस्माकं कुलपति आचार्यः हरेकृष्ण सत्पथि महोदयः अत्र राष्ट्रीय संस्कृत विश्वविद्यालये कुलपतित्वेन कार्यं निर्वहणं कृतवन्तः। तस्मिन्नेव समये तैः प्रायशः महाकाव्यद्वयम् अत्र विरचितम्। आदौ तावत् अहं चिन्तयामि यदहं स्मरामि भारतायनं तैः रचितम् एतद् भवति भारतायनं। सर्वेषां छात्राणां भवतु किमपि सोशियल् मीडिया कृते भवतु एतद् अहं प्रदर्शयामि। एतद् भारतायनं भवति। अन्यत् एकं भवति विश्वायनं भवति। एतद् विश्वायनं द्रष्टुं शक्यते वा सर्वे? आमां दृश्यते दृश्यते दृश्यते। अतः भारतायनं विश्वायनं अतः महाकाव्यद्वयं तैः विरचितं। विरच्य अपि महतीं प्रसिद्धिम् अपि अवाप। वस्तुतः तेषाम् उपरि बहवः शोधप्रबन्धः अपि निर्मितः इदानीम् अपि चलति। विश्वायनस्य उपरि विश्वायन महाकाव्यस्य वैदिक तत्त्वमिति एकं परिशीलनं मदीय ममैव अधीने इदानीं कार्यं चलति। सूर्यकान्त बेहरा इति कश्चन भवति, सः इदानीं कार्यरतः अस्ति। अतः भारतायनम् उपरि अपि प्रायशः डिलीट् जातम् इति अहं चिन्तयामि। जगन्नाथ संस्कृत विश्वविद्यालये अस्माकम् आचार्याः भवन्ति, प्रांशुपालः भवन्ति परमपुर गणेश आचार्यः गणेश त्रिपाठी महोदयः प्रायशः कृतवन्तः इति यदहं स्मरामि। अन्येपि एतेषाम् उपरि पण्डिचेरी मध्ये बहुषु स्थानेषु शोधकार्यं बहुषु विश्वविद्यालयेषु कार्यं चलति। अतः आचार्याणां हरेकृष्ण सत्पथि महोदयानां यद् काव्यं भवति, यद् खण्डकाव्यं भवति, शृङ्गेरी शतकम् इति खण्डकाव्यमपि तैः रचितम् अत्रैव यदा ते अत्र कुलपतयः आसन्। अनन्तरं तु यदा ते उत्कले आसन् ते तु तदानीमपि बहु किमपि रचितम् अस्ति। अनुवादग्रन्थाः भवतु, एतत्तु बहवः ग्रन्थाः ते प्रणयनं कृतवन्तः। अतः आचार्याः हरेकृष्ण सत्पथि महोदयाः इदानीम् अस्माकं उत्कलराज्ये न उत्कलराज्यस्य भारतवर्षस्य भारतदेशस्य अग्रगण्याः विद्वांसत्वेन विदिताः भवन्ति, सर्वविदिताः भवन्ति। अतः तेषां ये काव्यकृतयः भवन्ति, तेषां ये ग्रन्थाः भवन्ति, तद् सर्वं वयं संग्रहं कृत्वा
तद् कथम् एतदपि कर्तुं शक्यते यथा ग्रन्थावलित्वेन यः कश्चन पण्डिचेरी मध्ये अपि कश्चन करोति तेषां कंट्रीब्यूशन ऑफ संस्कृत लिटरेचर बाय द प्रोफेसर हरे कृष्ण सतपथी इति कश्चन करोति इति मया श्रुतम्। अत्रापि एकमासात् प्रागेव एकः कृतवान् रेजिस्ट्रेशन कृतवान् शिक्षा विभागे। अतः एतदुपरि अपि बहु किमपि शोधकार्यम् अस्माभिः कर्तुं शक्यते। तेषां काव्यशैली कथं तेषां काव्यरचनायां कथं सरस सुमधुर पदावली तैः व्यवह्रियते, कथं तेषां काव्येषु कथं देशस्य राष्ट्रस्य हितं ते सम्पादयन्ति चिन्तयन्ति तदपि अस्माभिः द्रष्टुं शक्यते। कवि वस्तुतः कवि यः भवति स तु किं करोति, राष्ट्रस्य हितं भवतु, राष्ट्रस्य मङ्गलं भवतु, प्रकृतेः संरक्षणं भवतु, शास्त्रस्य संरक्षणं भवतु, तत् सर्वविधः किं भवति रचना स तु निर्माति। अत्रापि तेषां ये हरे कृष्ण सतपथी महोदयानां याः कृतयः भवन्ति प्रायशः ताः सर्वाः कृतयः मया अवलोकितः। अस्माकम् उत्कलपीठे ते यदा आगताः अत्र तिरुपतिं प्रति तदानीं ते बहवः ग्रन्थाः अत्र समर्पिताः, नाम डोनेशन् रूपेण दत्तवन्तः। ते प्रायशः शताधिकाः ग्रन्थाः तैः अत्र दत्तोऽस्ति। अतः अस्माभिः तत्र संरक्षितः उत्कलपीठे एकः ग्रन्थागारः वर्तते। तत्र ग्रन्थागारे तेषां यद् ग्रन्थानां संरक्षणम् अस्माभिः कृतं तत्रापि मया दृष्टं, प्रायशः अवलोकितं, तेषां सर्वेषां ग्रन्थानाम् अवलोकनं मया कृतम्। अतः तत्र तेषां विषये एतद् अस्माभिः इदानीं कंटेम्पररी सोसाइटी यद् भवति तत्र अस्माभिः तेषां महाकाव्यानाम् उपरि अस्माभिः सम्यक् किं भवति शोधकार्यं यद् गवेषणाधारा इति विषयः अस्ति, शोधकार्यं छात्राणाम् इतोपि प्रेरयितुं वयं शक्नुमः। यतोहि किं भवति इदानीं संस्कृतस्य का दशा इति, संस्कृतस्य का स्थितिः, संस्कृतस्य इदानीं किं कर्तुं शक्नोति इति अस्माकं चिन्ता भवति। संस्कृतस्य न केवलं प्रचारार्थं, संस्कृतस्य न केवलं शास्त्र संरक्षणे, संस्कृतं न केवलं उद्योग प्राप्तौ एतद् न भवति। इदानीं किं भवति, संस्कृत द्वारा किम् अस्माभिः कर्तुं शक्यते, राष्ट्रस्य प्रगतिः, राष्ट्रस्य सुरक्षा, राष्ट्रस्य किं भवति मंगलम, राष्ट्रस्य अर्थनीति विस्तारं कथं कर्तुं शक्यते, अयं भवति इदानीं विषयः। कश्चन पृच्छति इदानीं संस्कृतस्य सुरक्षा आदौ करोतु इति। कदाचित् कुत्रचित् संगोष्ठ्यां कश्चन पृच्छति संस्कृतस्य सुरक्षा कथं भवति इति मार्गः इदानीं प्रदर्शनीयः। अहम् उक्तवान् संस्कृतस्य सुरक्षा मार्गः मास्तु, इदानीं भवन्तः देशस्य अस्य भारतवर्षस्य सुरक्षा कथं भवति चिन्तयन्तु। तत्र संस्कृत एव किं करोति, मार्गः प्रदर्शयति, कंट्रीब्यूशन करोति। संस्कृत भाषा नो चेत् अस्माकं शास्त्रं प्राचीनं ज्ञानं किं करोति, मार्गं प्रदर्शयति। अस्य राष्ट्रस्य सुरक्षा कथं भवति, अस्य राष्ट्रस्य प्रगति कथं भवति, अस्य राष्ट्रस्य विस्तारः कथं भवति, अस्य राष्ट्रस्य शान्तिः कथम् उपस्थापयति। इदानीम् अस्माकं समस्या समग्रस्य भूमण्डलस्य समस्या भवति शान्ति प्रतिष्ठापनम्। अतः शान्ति प्रतिष्ठापनार्थं किम् आवश्यकम्,
विश्वायने शान्ति विषये अस्माकम् आचार्याः हरेकृष्ण सत्पथि महोदयाः अपि लिखितवन्तः। शान्ति अस्माकम् इदानीं युद्धं प्रारब्धमस्ति। इस्रायेल् भवतु तत् हमास् भवतु यूक्रेन् भवतु रशिया भवतु युद्धस्य इदानीं किं भवति झञ्झावातः प्रचलति, भवन्तः सर्वे जानन्ति। कदापि तृतीय विश्वयुद्धं भवितुं शक्नोति, सूचना आगच्छति तदा तदा। सर्वे इदानीं सिद्धाः। इरान् इदानीं तस्मिन् कोणे सिद्धाः, एकस्मिन् कोणे चैना सिद्धः, एकस्मिन् कोणे पाकिस्तान सिद्धः, एकस्मिन् कोणे अमेरिका सिद्धः, रशिया यूक्रेन् सर्वे इदानीं सिद्धाः। तत्र संस्कृतस्य का भूमिका भवति? इदानीं संस्कृतस्य इयं भूमिका भवति शान्ति प्रतिष्ठापनम्। अस्माकं देशः बुद्धस्य देशः, अस्माकं देशः युद्धस्य नास्ति इति अस्माभिः प्रमाणीक्रियते। तदा तदा कदापि भारतेन केन सह भूखण्ड कृते भवतु धन कृते भवतु युद्धं न करोति। अस्माकं देशः वयं सदैव यदा कदापि युद्धम् अस्माभिः कृतं तदानीं किमर्थं स्वीय सुरक्षार्थं कृतं, तावदेव, अन्यत् किमपि नास्ति। अतः इदानीम् अस्माकं यद् अर्वाचीन आधुनिक कवयः भवन्ति तेषु अग्रगण्याः इमे तावत् भवन्ति इति मम मतं भवति। तदनन्तरम् अस्माकम् आचार्याः भवन्ति आचार्याः प्रमोद चन्द्र मिश्रवर्याः भवन्ति। इमे तावत् आशु कवयः भवन्ति। नाम झटिति तेषां रचना सहृदयानां मनः आकर्षयति इति अस्माभिः तेषां प्रतिभा विषये अस्माभिः दृष्टं जगन्नाथ संस्कृत विश्वविद्यालयतः। यदा अहं छात्रः आसम् तदानीम् अहं तैः सह सम्यक्तया मम परिचयः भवति। तेषामपि छात्रवात्सल्यं तथा भवति। यः कोऽपि छात्रः तेषां विषये प्रीतिं प्रदर्शयति। अतः तेषां यत् छात्रस्नेहः भवति, प्रीतिः भवति, वात्सल्यं भवति तत्तु अविस्मरणीयं भवति। अतस्तावत् तेषाम् आचार्याणाम् आशु ते कवयः भवन्ति। तेषां बहवः काव्य महाकाव्यमपि तैः रचितमस्ति। मूर्खशतकं भवति, खण्डकाव्यं भवति, जगन्नाथशतकं भवति, बहुधा तैः रचितमस्ति। तेषां काव्यकृतीनाम् उपरि अपि बहुधा तत्र छात्राः अपि शोधकार्यं कुर्वन्ति, इतोपि कर्तुं शक्नुवन्ति। तेषां यद् काव्यशैली भवति, रचनाशैली भवति, निर्माण संस्कृतस्य निर्माणशैली यद् भवति या भवति सा शैली तु अद्भुता भवति, चित्ताकर्षकः भवति, सुमधुर किं भवति शब्दाः भवन्ति तेषाम्। अतः तेषाम् आचार्याणां प्रमोद मिश्र महोदयानां ये तावत् कृतयः भवन्ति तेषां कृतीनां विषये अस्माकं शोधछात्राणां प्रेरयितुं शक्यते, नूनं प्रेरयितुं शक्यते। तदनन्तरम् इदानीम् अहम् अन्यत्र न गच्छामि। इदानीम् अस्माकम् इमे तावत् भवन्ति आचार्याः बुद्धेश्वर षडङ्गी महोदय, ये तावत् अस्माकम् अत्र सन्ति। आदौ तद् समाप्य कदाचित् समयः भवति चेत् अन्यत्र गच्छामि, नो चेत् अत्रैव विरामः स्वीकुर्मः। अस्माकं बुद्धेश्वर षडङ्गी महोदयाः अपि तेपि किं भवन्ति, तेषां कविता, तेषां काव्य महाकाव्य रचना शैली अपि अति अद्भुता भवति। मर्त्यवैकुण्ठम् इति तैः रचितः। अत्र यदा तिरुपतौ ते आसन् तदानीं मर्त्यवैकुण्ठं काव्यं तैः रचितं। तदपि तस्य उपरि अत्र शोधकार्यमपि जातमस्ति। मम अधीने
तेषाम् अपि एम्फिल् कार्यं कृतं मया। तद् शान्तिनिकेतनस्य उपरि कथं भवति शान्तिदूतम् इति तद् काव्यं भवति। तदुपरि रवीन्द्रनाथ ठाकुर उपरि बहुधा तैः लिखितमस्ति। भगवतः श्री जगन्नाथस्य उपरि तेषां यद् अद्भुत प्रतिभा भवति तदुपरि अपि अस्माभिः शोधछात्राणां प्रेरणा वयं दातुं शक्नुमः। अतः अत्रैव अस्माकं गणे इदानीं त्रयः मणयः ये सन्ति तेषां मणिनां या ज्योति भवति या प्रतिभा भवति तस्य एव वयं यदि किं कुर्मः सम्माननं कुर्मः अस्माकम् उत्कलस्य यद् संस्कृतस्य गति भवति निरवच्छिन्ना गति भवति तदपि प्रवाहमाना भविष्यति अभवत् अपि। इतोपि बहवः सन्ति अस्माकं उत्कलस्य ये भवन्ति कवयः भवन्ति अर्वाचीनाः कवयः भवन्ति। तेषां सूची यद्यपि तथा किमपि एतावत् पर्यन्तं न दृश्यते तथापि वयं तदुपरि किमपि प्रयत्नः कुर्मः अग्रे कुर्मः। यथा अर्वाचीनानां सर्वेषां कवीनां सर्वेषां कृतीनां कश्चन वयं कुर्मः संग्रहः कुर्मः। तस्य उपरि संग्रहस्य उपरि किमपि शोधकार्यं वा किमपि ग्रन्थावली एवं किमपि अग्रे अपि कुर्मः। परन्तु इदानीं यद् दृश्यते इदानीम् अस्माकं केशवचन्द्र आचार्यः जगन्नाथ संस्कृत विश्वविद्यालय आचार्यः केशवचन्द्र दास महोदयः अपि सन्ति। तेपि बहु सम्यक् साहित्य सेवां कृतवन्तः। तेषां यद् सृजनं भवति तेषां यद् कविता निर्माणं भवति तदपि समीचीनम् अस्ति। यद्यपि ते नैयायिकाः भवन्ति तथापि तेषां सृजनं यद् निर्माणं भवति तदपि अद्भुतं भवति। टेलिफिल्म किमपि तेषां साहित्यस्य उपरि जातम् अस्ति। अतः तेषाम् उपरि गवेषणा शोधकार्यम् अस्माभिः कर्तुं शक्यते। छात्राणां प्रेरणा अस्माभिः दातुं शक्यते। वस्तुतः इदानीं चिन्ता भवति समस्या अस्ति अस्माकम् उत्कलीय छात्राणां सर्वत्र भवति प्रवेशः अस्ति। परन्तु तेषां सर्वेषां छात्राणां कथंचित् उत्कलस्य संस्कृत तत्त्वनिहितं यद् काव्यं भवतु कवितां भवतु तद् कथंचित् तेषां यदि पुरतः वयं उपस्थापयितुं शक्नुमः। वस्तुतः अस्माकमपि अत्र भारः महान् अस्ति। ये तावत् अध्यापकाः भवन्ति तेषामपि महान् भारः अस्ति। अत्र तेषाम् उद्धरणे उत्कल संस्कृत उद्धरणे अपि महान् भारः वर्तते। रेस्पान्सिबल ऑफ द टीचर। अतः वयमपि एतद् कथं तेषाम् उद्धरणं कृत्वा वयं छात्राणां पुरतः यदि उपस्थापनं कुर्मः तर्हि छात्राः प्रेरणां प्राप्य तद् कार्यम् अवश्यम् अग्रे कर्तुं शक्नुवन्ति। अतः बहवः अस्माकं कवयः सन्ति। आचार्यः तत्र प्रफुल्लमिश्र महोदयः आचार्यः भागीरथी नंद महोदयः सन्ति नवदेहल्याम्। आचार्यः रवीन्द्र कुमार पंडा महोदयः सन्ति। अतः एते सर्वे आचार्यः रवीन्द्र कुमार पंडा महोदयः प्रताप षडंगी इदानीं सांसदः सन्ति। बालेश्वर मण्डलस्य सांसदः भवन्ति। प्रताप चरितम् इति महाकाव्यम् एकं तैः लिखितम् 2020 मध्ये। तद् बहु समीचीनः ग्रन्थः भवति। तस्य महाकाव्यस्य उपरि प्रायशः 3 विश्वविद्यालयेषु इदानीं चलति शोधकार्यं चलति। अत्यन्तम् उपादेयः ग्रन्थः भवति। तदा बेंगलुरु विश्वविद्यालये उत्कल विश्वविद्यालय अस्माकम् अत्र राष्ट्रीय संस्कृत विश्वविद्यालय शोधकार्यं चलति। आचार्यः रवीन्द्र कुमार पंडा महोदय प्राक्तन कुलपतयः श्री जगन्नाथ संस्कृत विश्वविद्यालय इदानीं बरोडा मध्ये सन्ति।
ते अपि न केवलं एतद् भवति, तत्रत्य ऐतिहासिककाव्यानामपि तैः अनुवादः इत्यादिकमपि कृत्वा पुरस्कारम् इत्यादिकं प्राप्तवन्तः। अपि च तरुणेषु कविषु अपि अस्माकं सन्ति बहवः। इदानीम् अस्माकं विश्वविद्यालयस्य डॉक्टर सोमनाथ दासः इति तेन अपि रचितः महाकाव्यम् इदानीम् अस्माकं प्रधानमन्त्री महोदयस्य उपरि नरेन्द्र मोदी चरितं किमपि न प्रकाशितं चलति, कार्यं चलति। अनुवादः ग्रन्थः तैः कृतः, तेन राष्ट्रपति पुरस्कार अपि प्राप्तमस्ति। अस्माकं भगिनी अपि साहित्य अकादमी पुरस्कार प्राप्तवती, डॉक्टर श्वेतपद्मा शतपथी, सा अपि काव्यं निर्मितवती, साहित्य अकादमी पुरस्कार प्राप्तवती। तदर्थं तस्याः काव्यस्य कृते सा प्राप्तवती। अतः तरुणानां कवीनां, तरुणीनां कवयित्रीणाम् अपि अस्माकम् उत्कलदेशे बहवः, तत्र बहूनां किमस्ति समाहारः वर्तते। अतः वयम् अस्माकं बहवः छात्राः आगच्छन्ति संस्कृत पठनार्थं पाठनार्थम्। अहं चिन्तयामि अस्माकं ये गुरवः सन्ति इमे तावत् आचार्याः हरेकृष्ण सत्पथी महोदया भवन्तु, आचार्याः प्रमोदचन्द्र मिश्र महोदया भवन्तु। अहं स्वयमेव प्रमाणभूतः भवामि यत् मम छात्रदशातः अहम् आचार्याणां प्रमोदचन्द्र मिश्र महोदयानाम् अत्यन्त सन्निकट भूत्वा अपि कार्यं कुर्वन् अस्मि। तस्मादेव कालात् अद्य पर्यन्तं यदा कदापि अहं किमपि सहायं पृच्छामि चेत् विना तत्र किं भवति क्लेशेन ते समाधानं कुर्वन्ति। कदापि ते इदं मया कर्तुं न शक्यते, एतद् समस्या मम नास्ति इति ते कदापि न कथयन्ति। परन्तु अत्र अहं तिरुपतौ पश्यामि, अस्माकं कदाचित् किं भवति बाधा भवति, छात्राणां किं भवति किमपि यदि समस्या आयाति अस्माकं सविधे बाधा भवति। अतः वयम् एतत्तु अहं चिन्तयामि अस्माकं ये भवामः अध्यापकाः, अयं तु भारः अस्माकम् अस्ति। अस्माकम् उत्कलदेशस्य संस्कृत कथं तद् उत्पत्ति स्थानात्, तद् गीतगोविन्दस्य भवतु, विश्वनाथस्य भवतु, नो चेत् तत्र किं भवति यद् शिलालिपि भवतु, तस्मात् आरभ्य अद्य पर्यन्तं यत्र यत्र तस्य किमस्ति काव्य ग्रन्थानां भवतु, कवितानां भवतु, संग्रहणं कृत्वा यदि वयं प्रदर्शनं कुर्मः, छात्राणां पुरतः उपस्थापनं कुर्मः, तर्हि अस्माकं छात्राः प्रतिभावन्तः, ते सर्वे नूनमेव अस्माकं छात्राः तद् कार्यं सम्पादयन्ति इति मम किं भवति आशा भवति। अतः अहम् अधिकः समयः न स्वीकरोमि, एतावत् उक्त्वा विरमामि विस्तरात्। जयतात् भारतवर्षं, जीयात् गिरिबाणं भारती। नमो नमः। धन्यवादाः आचार्याः। भवन्तः सम्यक् रूपेण फालिपुलाकन्यायेन अत्र उत्कलस्य अर्वाचीन काव्येषु गवेषणाधारा इति विषयम् अत्र उपस्थापितवन्तः। यथा भवन्तः श्रुतवन्तः, अस्माकं सभापतयः उक्तवन्तः, उत्कलस्य बहवः कवयः सन्ति, उत्कलस्य संस्कृति भवति, विशिष्ट संस्कृति, तत्र बहवः विषयाः भवन्ति गवेषणार्थं। परन्तु अत्र भवन्तः स्थालिपुलाकन्यायेन अत्र अस्माकं सभापतीनां हरेकृष्ण सत्पथी महोदयानां काव्यानाम् उपरि कथम् अस्माकं शोधछात्राः गवेषणं करिष्यन्ति, तेषां काव्यद्वयं विश्वायनं भवति, अपरमेकं भवति भारतायनम्। एतदतिरिक्तं ते उत्कल भाषया बहवः ग्रन्थान् प्रणीतवन्तः। यथा भवन्तः अत्र उक्तवन्तः, राष्ट्र उन्नतये किं किं करणीयं संस्कृत माध्यमेन। अत्र
अस्माकम् आचार्याः तेषां काव्ये सर्वं प्रदर्शितवन्तः। राष्ट्रस्य सुरक्षा, राष्ट्रस्य प्रगतिः, राष्ट्रे वा राष्ट्रशान्तिः कथं प्रतिष्ठापनीया अस्मिन् विषये तत्र भवन्तः सम्यक् उपस्थापितवन्तः। पुनश्च अस्माकम् आचार्याः भवन्ति प्रमोदचन्द्र मिश्र महोदयाः। तेषां या विशिष्टा शैली वर्तते तत्र तेषां काव्यानाम् उपरि यथा मूर्खशतकं वर्तते, जगन्नाथशतकं वर्तते, तेषां काव्यानाम् उपरि अस्माकं छात्राः अपि गवेषणं कर्तुं प्रभवेयुः। एतदतिरिक्तं पुनश्च भवन्तः अस्माकं समन्वयक महोदयानां बुद्धेश्वर षडङ्गिनः यानि काव्यानि सन्ति तेषु काव्येषु मर्त्य वैकुण्ठम् इति भवति काव्यं। मर्त्य वैकुण्ठे कुत्र कुत्र गवेषणा इदानीं प्रचलति वा अभवत् अस्मिन् विषये भवन्तः आलोचितवन्तः। शान्तिदूतम् अस्मिन् विषये अपि भवन्तः उपस्थापितवन्तः। एतत् अतिरिक्तं यतोहि भवन्तः स्थालीपलाकन्यायेन बहवः कवयः सन्ति, यथा अस्माकम् अरुणरञ्जन मिश्र महोदयाः, भागीरथी नन्द महोदयाः, बनवाली विशाल महोदयाः, सोमनाथ दास महोदयाः, गोपबन्धु मिश्र महोदयाः, प्रफुल्ल कुमार मिश्र महोदयाः, एते उत्कलीयाः कवयः बहवः कवयः सन्ति, येषां बहूनि काव्यानि सन्ति। तेषां काव्यानाम् उपरि अस्माकं छात्राः गवेषणं कर्तुं प्रभवेयुः। अस्माकं गुरवः केशवचन्द्र दास महोदयाः सन्ति, रवीन्द्र कुमार पण्डा महोदयाः सन्ति, येषां विषये भवन्तः अत्र उपस्थापितवन्तः। प्रतापचरितम् अस्माकं बालेश्वर मण्डलस्य तत्र लोकसभा सदस्याः भवन्ति इमे, सांसदः भवन्ति इमे, तेषां काव्यं वा भवति प्रतापचरितम्। तेषां काव्यानाम् उपरि कुत्र कुत्र गवेषणम् इदानीं प्रचलति अस्मिन् विषये भवन्तः सम्यक् उपस्थापितवन्तः। समयस्य अभावे तत्र बहवः विषयाः आसन्, बहवः कवयः अस्माकम् उत्कलीयाः उत्कलेषु राजन्ते, तेषां कृतीनाम् उपरि अस्माकं छात्राः गवेषणं कर्तुं प्रभवेयुः। अतः भवतां कृते व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। धन्यवादः। अस्तु, तर्हि अत्र ये सर्वे अस्माकं श्रोतारः भवन्ति, अंशग्रहीतारः भवन्ति, शोध छात्राः भवन्ति, येषां कृते अयं कार्यक्रमः, तेषां कृते इदानीम् अहं धन्यवादार्पणं करिष्यामि। अत्र बहवः शोधछात्राः संयोजिताः सन्ति, यथा अस्माकं रायगंज विश्वविद्यालये गवेषणां करोति अस्माकं छात्रः विश्वनाथ महतो। इदानीम् अस्य कार्यक्रमस्य टेक्निकल अंशं यः पश्यति, इदानीं सः दिल्ली मध्ये स्थित्वा एव सर्वं चालयति। पुनश्च अस्माकम् आचार्याः राष्ट्रीय संस्कृत विश्वविद्यालयतः तिरुपतितः सी ललिताराणी महोदयाः अस्माभिः सह संयोजिताः सन्ति। धनञ्जय भंज महोदयाः अत्र उपस्थिताः सन्ति। तत्र गंगाधर मेहर विश्वविद्यालयतः डॉक्टर सुनेली देई महोदयाः, गतिकृष्ण पाणिग्राही महोदयाः झारखंड प्रदेशतः, पुनश्च जीएस चौधरी महोदयाः, ये सदैव मेसेज माध्यमेन अस्मान् प्रेरयन्ति। यदा भवन्तः पश्यन्तु तेषां कथं सरल संस्कृतेन तत्र श्लोकः वर्तते, अस्मान् सदैव ते उत्साहयन्ति। तत्र हरिश्चन्द्र होत्रिपादाः, तत्र कामाक्षी चन्नेल महोदयाः केरलतः संयोजिताः सन्ति। नारायण नम्बोदरी महोदयाः, अस्माकं संस्कृत एक्सप्रेस महोदयाः प्रोफेसर सत्यनारायण आचार्य महोदयाः, ये अत्र संयोजिताः सन्ति, अस्मान् प्रेरयन्ति संस्कृतं कथं कथनीयम्, अनर्गलतया कथं संस्कृतं कथनीयं, ते सदैव अस्मान् प्रचोदयन्ति। अस्माकम् आचार्याः भवन्ति प्रमोदचन्द्र मिश्र महोदयाः, येषाम् आशीर्वचनं, येषां स्वागतभाषणं सर्वे वयं भवन्तः श्रुतवन्तः। पुनश्च अत्र बहवः शोधछात्राः भवन्ति, यथा सुब्रत सरकार, शोभा मण्डल, तत्र सुशान्त मण्डल एवं प्रकारेण बहवः शोधछात्राः सन्ति। अस्य कार्यक्रमस्य निर्देशकाः उमाकान्त पण्डा महोदयाः अत्र उपस्थिताः सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः व्यासश्री परिवार पक्षतः अहं साधुवादं कृतज्ञतां धन्यवादं च विनिवेदयामि। पुनश्च इदानीम् आगामिनि भानुवासरे अस्माकं कः कार्यक्रमः भविष्यति अस्मिन् विषये यदि काचित् सूचना स्यात् तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयकवर्यान् ते अत्र उपस्थापयन्तु इति। आचार्यः।
अस्तु धन्यवादाः प्रशान्तकुमार महला महोदयाः। ज्ञानरञ्जन पंडा महोदयानां व्याख्यानम् अति उत्तमम्। तत्र पश्यन्तु चर्वितचर्वणं न कृतम्। नैषधीयचरितस्य पठनकाले किं भवति, एकस्याः घटनायाः पुनः पुनः एव व्याख्यानं भवति, पुनः पुनः एव वर्णनं भवति। तेन तु कवित्वप्रतिभायाः विकासः अस्ति, शब्दसौष्ठवस्य विकासः अस्ति, किन्तु पाठकः तदेव पठित्वा पठित्वा कदाचित् स्वकीयम् अरुचिं प्रकाशयन्ति। तथैव ज्ञानरञ्जन पंडा महोदयेन किं कृतं, न ये तु प्रसिद्धाः सन्ति तेषां नाम तेन न गृहीतम्, न गृहीताः न गृहीतम्, किन्तु अप्रसिद्धा नाम प्रतापचरितं पश्यन्तु। प्रतापचरितम् अर्वाचीन, अत्र तु अर्वाचीन काव्यधारा चलति, एतदर्थं सम्यक्तया एव अर्वाचीनम्। अस्माकं तु हरेकृष्ण सत्पथि महोदयानां विश्वायनं भारतायनं कदाचित् अर्वाचीन साहित्यस्य माइल स्टोन भवति। पुनश्च अस्माकं रवीन्द्र पंडा महोदयानाम् अर्वाचीन काव्यधारा, यथा अरुण रंजन मिश्र महोदयानाम् अर्वाचीन काव्यधारा तथैव एषा। प्रफुल्ल मिश्र महोदयानां तथैवापि काव्यधारा प्रचलति, पूर्णतया एव मुक्त छन्दसा लिखन्ति। कदाचित् प्रियव्रत मिश्र महोदयाः, तेषामपि अत्यन्तमेव सुन्दरम् अस्ति उपस्थापनम्। पराम्बाश्री जोगमाया, तेषामपि रजसुन्दर मिश्र महोदयानां, गणेश त्रिपाठी महोदयानामपि अस्ति, प्रमोद चंद्र मिश्रवर्याणां, गोविंद चंद्र मिश्र महोदयानामपि अत्यन्तं तु सुन्दराणि काव्यानि सन्ति। केशव चंद्र दास महोदयानां तु भवती श्रुतमेव, पंडित दिगंबर महापात्र महोदयानामेव चरितम् अस्माभिः श्रुतं। पुनश्च अस्माकम् अत्रैव क्रमे सम्बलपुर मण्डलस्य कश्चन तस्यापि नाम अस्माभिः एव श्रुतं। पुरी मदरे भुवनेश्वर कर महोदयाः सन्ति, तेषामपि रचना सुन्दरी भवति। अपि च ब्रजसुन्दर मिश्र महोदयानां चर्चा तथा मनमोहन आचार्य महोदयाः सन्ति, तेषामपि रचना अत्यन्तं सुन्दरं। भागीरथी नंद महोदयानां रचना सर्वत्रैव प्रायः प्रशंसितं भवति रचना। और इदानीं रचना क्षेत्रे सूर्यमणिरथ महोदयानां रचना अपि प्रायशः अत्यन्तं सुन्दरी भवति। इमे भवन्ति किं न अर्वाचीनेषु अपि अर्वाचीनाः। अच्छा, मत्कृत काव्यस्यापि चर्चा कृता। तत्र मर्त्यवैकुण्ठ महाकाव्यं 43 सर्गात्मकम्। इदानीं भाइना न श्रूयते। ध्वनि न आगच्छति। म्यूट् अस्ति। तत्र पश्यन्तु, इदानीं तु मम प्रायशः एका रचना वर्तते श्रीक्षेत्र लीलामृतं। तत्रैव उत्कलपीठत एव प्रकाशनं तस्य भविष्यति। और तस्य उपरि अपि प्रायशः रजिस्ट्रेशन करोति अस्माकम् एका छात्रा। और शतकत्रयं, दक्षिणेश्वरी शतकम् और महाप्रसाद शतकम्, दक्षिणेश्वरी शतकम् और श्री शतकम्, शक्ति शतकम् इति उच्यते। शतकत्रयम् तत्रापि अस्ति। सूर्यमहिम्न स्तोत्रम् एकम् अस्ति। अनेनैव प्रकारेण प्रायशः बह्व्यः रचनाः सन्ति, यासां रचनानाम् उपरि कदाचित् तु विभिन्नम् अध्ययनं नाम भवन्तः कुर्वन्तु यत् सामाजिक अध्ययनम्, आर्थिक अध्ययनं, संस्कृत छात्राणां समस्या निर्धारणात्मकम् अध्ययनं, यूनां अध्ययनं, पुनश्च नारीणां सामाजिक स्थितिमुरीकृत्य। इदानीं पश्यन्तु, मम अधीने एकः छात्रः कार्यं करोति भारतवर्षे तृतीय लिंगानां सामाजिक स्थिति विषयमुरीकृत्य तत्र तु गवेषणां करोति।
नवीनतया एव चिन्तनं भवति। अतएव नवीनकाव्यकाराणां मध्ये तादृशं चिन्तनम् आगच्छति। अस्तु, अद्य तु अस्माकं परिसमाप्तिर्भवति। अत्रैव अर्वाचीन काव्यधारायाः आगामिनि मासात् एव व्यासश्री ज्ञानमण्डले ज्ञान भारतीय ज्ञान परंपरा इति विषयम् उररीकृत्य एव शतव्याख्यानानि भविष्यन्ति। तत्र सर्वेषां स्वागतम्। अद्य पुनश्च अहं तु ज्ञानरञ्जन पण्डा महोदयस्य उपस्थापन निमित्तमेव अहं कृतज्ञतां ज्ञापयामि। इमे तु अयं ज्ञानरञ्जन पण्डा महोदय सदा सर्वदा उत्साही पुरुषः। यत्र किमपि भवन्तः वदन्तु नाम स झटित्येव गत्वा तत् साधयति। प्रायशः भवतां ज्ञानं न स्यात्, अहं तु इतः पूर्वमेव उक्तवान् अन्यं, किन्तु यदा तु तदा निष्फलतां प्राप्तवान् तदा झटित्येव ज्ञानरञ्जन पण्डा मया प्रार्थितः। तत् वदति अस्तु संस्कृतस्य कृते कार्यमस्ति, करिष्यामः, किं न। एतादृशाः युवकाः इदानीम् अपेक्ष्यन्ते। अन्यथा कार्यद्वयं संस्कृतस्य कारयित्री प्रतिभा अपेक्षिता, पुनश्च संस्कृतस्य अस्माकं ये भ्रातरः ये कनिष्ठाः सन्ति तेषां वृत्तिः कुत्र कथं भविष्यति, तदर्थमपि अस्माकं दायित्वमस्ति। यत्र कुत्रापि वयं स्मः कथं चिन्तति कर्तुं प्रभवामः। इयमेव परंपरा अस्माकं गुरुचरणानां हरे कृष्ण सत्पथि महोदयानां स्वयमेव निन्दितः सन् उत्कलीयानां विकासार्थं बहुकार्यम् अनेन कृतम्। तथैव अस्माकं ये छात्राः सन्ति यत्र कुत्रापि सन्ति तेषां कृते अपि अस्माकं कर्तव्यं वर्तते। अस्तु, अनेनैव प्रकारेण 2 शतव्याख्यानं 2 अस्ति। अतएव सर्वत्र व्याख्याने ये अस्माकम् आधारपुरुषाः विद्युत् पुङ्गवः समागता तेषां सर्वेषां कृते कृतज्ञतां व्याहृत्य पुनश्च नवीनवृक्षस्य रोपणार्थं भारतीय ज्ञान परंपरा तदर्थं भवतां सर्वेषाम् अमूल्यं चिन्तनं मार्गदर्शनं वयम् इच्छामः। आगामिनि भानुवासरे एव तस्य उपरि चर्चा भविष्यति। भारतीय शिक्षा नीति मध्ये भारतीय ज्ञान परंपरा अस्माकं इंडियन नॉलेज सिस्टम। अस्तु, इदानीं तु शान्तिपाठस्य कालः समागतः। अहं पण्डा महोदयम् अनुरुन्धे ये तु शान्तिमन्त्रम् उपस्थापयति। ओम परमात्मने नमः। ओम देहो शांति, अंतरिक्षं शांति, पृथिवी शांति, रापः शांति, औषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। अनम्यूट कुर्वन्तु। विश्व शांति कामनां कृत्वा प्रार्थनां करिष्यामः। सर्वे सर्वेभ्यो नमो नमः। जयतु अनुसंधानम व्यासाय नमः। सर्वेभ्यो नमः। जयतु व्यासाय नमः।